ओम श्री गुरुभ्यो नमः। श्राव्या, Yes, ma'am. you can tell. ओम श्री गुरुभ्यो नमः। Om Shri Gurubhyo Namaha. श्री कृष्णाय परमात्मने नमः। Om Shri Krishnaya Paramatmane Namaha. श्रीमद्भगवद गीता अथ द्वितीयोऽध्यायः सांख्ययोगः. Today we will practice 31st shlokam of second chapter. Okay. Yes. स्वधर्ममपि चावेक्ष्य स्वधर्ममपि स्वधर्ममपि चावेक्ष्य चावेक्ष्य स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य 3 times. स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य न स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि न विकम्पितुमर्हसि न विकम्पितुमर्हसि न विकम्पितुमर्हसि न विकम्पितुमर्हसि न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धि धर्म्याद्धि double ध and dharmya dharma is there and ya sound is also there and dhi double dha धर्म्याद्धि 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 युद्धाश्रेयोन्यत् युद्धाश्रे double ch and dra sound yo double sound is there and nyat. Okay. युद्धाश्रेयोन्यत् युद्धाश्रेयोन्यत् युद्धाच्छ्रेयोऽन्यत् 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 धर्म्याद्धियुद्धाश्रेयोन्यत् धर्म्याद्धियुद्ध्यात् युद्धाच्छ्रेयोऽन्यत् धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् धर्म्याद्धियुद् युद्धाच्छ्रेयोऽन्यत् one more 2 times धर्म्याद्धियुद्धाश्रेयोन्यत् धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते धर्म्याद्धियुद्धाश्रेयोन्यत् क्षत्रियस्य न विद्यते धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न यस्य न विद्यते धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते 2 more times धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते धर्माद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते धर्माद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि न विकम्पितुमर्हसि धर्म्याद्धियुद्धाश्रेयोन्यत् धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत् क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते
स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते धर्म धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते Okay, I will say the entire shlokam. Try to tell 3 times. Okay. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते Very good. Okay. So now one more time, single time. I will also say, you will also say. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म धर्माद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते You're telling? Yes. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते ॐ सर्वश्लोकाक्षरदोषनिवारणम् एतत्फलं श्रीकृष्णपादारविन्दार्पणमस्तु हरिः ॐ हरि ओं तत्सत्